आयुर्यन्ति येन प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति ईश एव शारीर आत्मा तस्मात् वा एकस्मात् प्राणायात् आत्मा मनोमयः तेनैष पूर्णः तस्य पुरुषविधता तस्य यजुरेव शिरः दक्षिणः पक्षः सामोत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा श्लोको भवति यतो वासो निवर्तन्ते ब्रह्मणो विद्वान् तस्यैष एव शारीर आत्मा तस्मात् वा एकस्मान् मनोमयात् तेनैष पूर्णः तस्य पुरुषविधता तस्य श्रद्धैव शिरः